अथ अथर्वशीर्ष प्रारंभ। श्री गणेशाय नमः। ओम भद्रकर्णे विष्णुशाय देवः भद्रपक्षमाक्षजात्रः वीर्यजात्रः श्रीरङ्गेष्टुष्टुनुभिः वैश्यं देववितं यदाहु। ओम स्वस्ति न इंद्र वृद्रश्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्र अरिष्णेमिः स्वस्ति न बृहस्पतिः दधातु। ओम शांति शांति शांतिः। अथ श्री गणपति अथर्वशीर्ष व्याख्यास्यामः। ओम नमस्ते गणपतये त्वमेव प्रत्यंश तत्त्वसि त्वमेव केवलं कर्तासि त्वमेव केवलं धातासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षाद्मासि नित्यं सत्यं वच्मि सत्यवच्मि अवतो माम अवक्तारम् अवक्षोत्रारम् अवधातारम् अवानुवाच शिष्यम् अवपाश्चातात अवपुरस्तात अवोत्तरातात अवदक्षिणातात अवचोधातात अवोद्धरातात सर्वतो मां पाहि पाहि सन्मन्तात त्वं वाङ्मयः स्वः चिन्मयः त्वं आनन्दमयः स्वः ब्रह्मामयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वसिष्ठति सर्वजगदिदं त्वयि लयमेष्यति सर्वजगदिदं त्वयि प्रतीति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारो सुतेति नित्यं त्वं शक्तित्रयात्मकं त्वं योगिनो ध्यायन्ति नित्यं तं ब्रह्मा त्वं विष्णुस्तं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरो गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरः अनुस्वारः परतन्त्रः अर्धनिश्चितं तारणरुदम् एतत्त्वमनुस्वरूपम् अकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तिरूपं बिन्दुतरूपं नाथसन्धानं सहिता सन्धि सैषा गणेशविद्या गणकृषि निषद गायत्रीछन्दः गणपतिर्देवता। ओम गणपतये नमः। एकदन्ताभिघ्नः वक्रतुण्डः धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वर्धन् हस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धाणु लिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवजगत्कारणं अच्युतम् अविर्भूतः च सृष्टादौ प्रकृतिपुरुषात् परं यो एवं ध्यायन्ति यो नित्य सो योगी योगिनः वरः। नमः व्रात्पतये नमः गणपतये नमः प्रथमपतये नमस्ते स्थूलम्बोदरे गदन्ताय विघ्नाशिनि सुताय श्रीवर्धमूर्तये नमो नमः। एतत् अथर्वशीर्ष योदिते स ब्रह्माभुवाय कल्पते स सर्वतः सुखमेदते स सर्वविघ्नबाधते स पंचमहापापात् प्रमुच्यते। सायं मध्याह्नो दिवसकृतं पापनाशयति प्रातर्माध्याह्नो रात्रिकृतं पापनाशयति। सायं प्रातः प्रायश्नो अपापो भवति सर्वत्र दैहिग्नो पविघ्नो भवति धर्मार्थकाममोक्षं च विदति। इदम् अथर्वशीर्ष शिष्याय न देयं यो यदि महासादति स पापीयान् भवति सहस्रवर्तनात् ये कामोदितेत् ततमनेन साधयेत्। अनेन गणपतिमभिषिच्य सवाग्मी भवति चतुर्थ्या मनसं जप्ति स विद्यावान् भवति इत्यर्थवर्णवाक्यं ब्रह्माद्या वर्ण विद्यात् न बिभेति कदाचनेति। यो दुर्वाक्यरजति यशो वैषोणपो भवति यो लाजिरति स वशवान् भवति यः मेधावान् भवति यो मोदकसहस्रनियति स वाञ्छितफलं वाप्नोति यः साज्यसमीर्वधिजति स सर्वलभते। अष्टो ब्राह्मणान् समग्रगाहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधो वा जत्वा सिद्धो मन्त्री भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते ससर्विद् भवति यः एव वेद इति उपनिषद। ओम सह नावतु सौनो भुनक्तु सह वीर्य करवावहे तेजस्विनानामधिमस्तु मा विद्विषावहे। ओम भद्रकर्णे विष्णुशाय देवः भद्रपक्षमाक्षभिर्जतरः श्रीरङ्गेष्टुष्टुनुभिः विषं देवितं ददाहु। ओम स्वस्ति न इंद्रो वृद्रश्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रो अरिष्णेमिः स्वस्ति नो बृहस्पतिः दधातु। ओम शांति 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 इति। श्री गणपति अथर्वशीर्ष समाप्तम्।